अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविधौ मलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीम् अद्य चिन्तनावसरे कारिकायां त्रयोविंशतिकारिकायां किम् उक्तम् इति किञ्चित् चिन्तयामः। स्वल्पसमयमेव भवति। समवायिकारणत्वं द्रव्यस्यैवेति विज्ञेयं गुणकर्ममात्रवृत्तिज्ञेयम् अथापि असमवायिहेतुत्वम् इति कारिका वर्तते। अत्र द्रव्यस्य एव समवायिकारणत्वम् इति विज्ञेयम्। समवायिकारणत्वं सर्वत्र सर्वदा द्रव्ये एव भवति। द्रव्य अतिरिक्तेषु समवायिकारणत्वं न तदा वर्तते न वर्तते। द्रव्ये इत्युक्ते अर्थात् किं भवति, पृथिव्यादि नव अन्यतमे समवायिकारणता वर्तते इति स्वीकृतं। तदेव खलु द्रव्यम् इत्युक्ते नवद्रव्याणि वर्तन्ते खलु। पृथिव्यादि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनासि इति नवद्रव्याणि वर्तन्ते खलु। तेषु एव समवायिकारणता वर्तते इति स्वीकृतं। पृथिव्यादि नवद्रव्याणां समवायिकारणत्वम् इत्युक्ते किं भवति, समवायसम्बन्धावच्छिन्न कार्यतानिरूपित तादात्म्यसम्बन्धावच्छिन्न कारणत्वं तेषां साधर्म्यम् इति वक्तुं शक्यते। इदानीं साधर्म्यप्रकरणमेव खलु प्रचलति। अतः अत्र समवायिकारणत्वं द्रव्यस्यैवेति विज्ञेयं समवायेति स्पष्टतया उक्तं। तत्र न कापि बाधा वर्तते, सम्यक् उक्तं। तदा अथापि इत्युक्ते अपि च एवं च असमवायिहेतुत्वं गुणकर्ममात्रवृत्ति ज्ञेयम्। असमवायिकारणत्वं तु गुणे कर्मणि एव वर्तते इत्यपि ज्ञेयम्। अत्रापि अस्माकं न कापि बाधा वर्तते। अतः असमवायिहेतुत्वं गुणकर्मणि एव गुणे वा कर्मणि वा वर्तते। एतत्तु अस्माकं ज्ञातमेव। किन्तु अत्र ग्रन्थकारेण किम् उक्तं, गुणकर्मेऽपि असमवायिकारणत्वं गुणकर्मभिन्नानां वैधर्म्यं न तु गुणकर्मणोः साधर्म्यम् इत्यत्र तात्पर्यम् इति वयं वदामः। यद्यपि कार्यं भवति चेत् द्रव्ये या गुणे कर्मणि तस्य समवायिकारणं द्रव्यमेव भवति। गुणः द्रव्ये एव तिष्ठति, गुणाः द्रव्ये एव तिष्ठन्ति, क्रिया च कर्म च द्रव्ये एव तिष्ठति। द्रव्यगुणकर्मणां यद्यपि कार्यं भवति, द्रव्यगुणकर्मणि कर्मसु यद्यपि कार्यं भवति तस्य समवायिकारणं सर्वदा द्रव्यमेव भवति। अत्र न किञ्चिदपि अस्माकं बाधा वर्तते। यदि घटस्य समवायिकारणं किं वदामः, घटस्य समवायिकारणं कपालः इति वदामः इति चिन्तयामः। घटस्य असमवायिकारणं कपालसंयोगः भवति। यदि पटस्य समवायिकारणं तन्तवः इति वदामः, असमवायिकारणं तन्तुसंयोगः इति भवति। अत्र तदेव पटरूपस्य, पटे वर्तमानरूपस्य कारणं किं भवेत्, असमवायिकारणम् इत्युक्ते तन्तुरूपमेव भवति। अतः अत्र संयोगः वा रूपं वा असमवायिकारणं गुणः एव वर्तते। गुणे एव खलु, गुणे या कर्मणि वर्तते। यदि कर्मणि अपि यदि वयं पश्यामः, वृक्षस्य उपरि शाखायां पक्षी तत्र वर्तते। पक्षी तत्र वर्तते इत्युक्ते वृक्षपक्षिणोः मध्ये संयोगः वर्तते खलु। तस्य संयोगः वर्तते चेत् तस्य संयोगस्य समवायिकारणं कः भवति इत्युक्ते वृक्षः भवति इति वक्तुं शक्यते। किन्तु पक्षी अपि तत्र समवायिकारणं भवति। तदा समवायिकारणं पक्षी भवति चेत् असमवायिकारणं किं भवति इत्युक्ते तस्मिन् पक्षिणि यद् उड्डयनक्रिया वर्तते खलु, उड्डयनेन खलु आगत्य तत्र उपविशति। अतः तद् उड्डयनक्रिया तत्र समवेतं भवति। अतः समवायिकारणे आसन्नं प्रत्यासन्नं कारणं, समवायिकारणे पक्षिणे आसन्नं प्रत्यासन्नं कारणम् उड्डयनक्रिया असमवायिकारणम् इति वक्तुं शक्यते। तदा यदा ग्रन्थकारः वदति असमवायिकारणत्वं गुणकर्मभिन्नानां वैधर्म्यं न तु गुणकर्मणोः साधर्म्यम्
किमर्थम् एवम् अतः गुणकर्ममात्रवृत्ति खलु असमवायहेतुत्वं गुणाः वर्तन्ते चतुर्विंशतिगुणाः वर्तन्ते खलु रूपरसगन्धस्पर्शादिकं सर्वमपि चतुर्विंशतिगुणाः वर्तन्ते किन्तु आत्मनि वर्तमानाः ज्ञानादिगुणाः ज्ञान इच्छय एतत् ज्ञानादिगुणाः कदापि असमवायिकारणं न भवन्ति तत्र अव्याप्तिः स्यात् सर्वेषु गुणेषु असमवायहेतुत्वं वर्तते वा इत्युक्ते न सर्वेषु गुणेषु असमवायिकारणत्वं नास्ति यतः ज्ञानादीनां तत्र असमवायिकारणता नास्ति इति कारणात् अतः किमुक्तं तद्वारेणेव तत्र गुणकर्ममात्रवृत्ति इत्युक्ते तदा न स्वीकर्यं तस्य साधर्म्यार्थं न उक्तं किन्तु गुणकर्म भिन्नानां वैधर्म्यमेव अत्र उक्तम् इति उक्तम् अस्माकं चिन्ता साधर्म्यप्रकरणं प्रचलति सर्वत्र साधर्म्यम् इत्येव ग्रन्थकारः वदति अत्रापि एवमेव दृश्यते साधर्म्यमित्येव दृश्यते गुणकर्ममात्रवृत्ति असमवायहेतुत्वं समवायिकारणत्वं द्रव्यस्यैव इति वैधर्म्यं किमर्थम् उक्तम् इत्युक्ते एतदर्थमेव ज्ञानादिषु ज्ञानादिगुणेषु असमवायिकारणता नास्ति इति वक्तुमेव अतः तत्र नास्ति गुणकर्मभिन्नानाम् इत्युक्ते द्रव्याणामपि तत्र असमवायिहेतुत्वं नास्ति अथवा असमवायि किं वदति अथवा असमवायिकारणवृत्ति सत्ताभिन्नजातिमत्वं तदर्थः तेन ज्ञानादीनाम् असमवायिकारणत्वविरहेते न क्षतिः तदा किं वदति अथवा असमवायिकारणवृत्तिसत्ताभिन्नजातिमत्वम् इत्युक्ते असमवायिवृत्ति द्रव्यसमवायिकारणं वर्तते गुणः वा कर्म वा असमवायिकारणं भवति तत्र सत्ताजातिः वर्तते खलु गुणेषु कर्मणि च सत्ताजातिः वर्तते किन्तु अस्माभिः सत्ताभिन्नजातिः स्वीकरणीया द्रव्ये गुणे कर्मणि च सत्ताजातिः वर्तते यदि सत्ताभिन्नजातिः इत्युक्ते किं भवति गुणत्वमपि भवति कर्मत्वमपि भवति सत्ताभिन्नजातिः द्रव्यत्वमपि भवति अतः द्रव्ये तत्रापि अतिव्याप्तिः स्यात् अत एव असमवायिकारणवृत्तिः इति उक्तम् यदि असमवायिकारणवृत्तिः न वदामः सत्ताभिन्नजातिं वक्तुं द्रव्यत्वजातिरपि भवेत् खलु किन्तु द्रव्ये तु असमवायिकारणता नास्ति खलु अतः सत्ताभिन्नजातिः असमवायिकारणत्वमपि उक्तम् असमवायिकारणवृत्ति सत्ताभिन्नजातिमत्वं सत्ताभिन्नत्वं यदि न वदामः तदा किं भवति सत्ताभिन्नजातिः नास्ति चेत् असमवायिकारणवृत्ति सत्ताभिन्नत्वं न वदामः जातिमत्वम् असमवायिकारणवृत्ति जातिमत्वं तत्रापि पुनः द्रव्ये अतिव्याप्तिः स्यात् अतः केवल सत्ताभिन्नजातिमत्वकथनेन किं भवति द्रव्ये अतिव्याप्तिः भवति इति कारणादेव असमवायिकारणवृत्ति सत्ताभिन्नजातिमत्वं तदर्थः एवं यदि परिष्कारं कृत्वा स्वीकुर्मः लक्षणं तदा तेन ज्ञानादीनाम् असमवायिकारणत्वविरहेति न क्षतिः यदि ज्ञानादीनां तत्र असमवायिकारणत्वं नास्ति चेदपि तत्र यदा गुणे वर्तते तत्र गुणत्वजातिः वर्तते खलु असमवायिकारणवृत्ति सत्ताभिन्नजातिमत्वं गुणत्वजातिः तादृशजातिमत्वं तेषां वक्तेषु वर्तते इति कारणात् तत्र न कोऽपि अव्याप्तिः स्यात् इति कारणात् लक्षणम् एवं परिष्कृतम् आसीत् धन्यवादाः सर्वे सन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।